स्वरे नित्यम् आयुकामात् सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं विकीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं कटाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशैतु गजाननं द्वादशैतानि नामानि विस्मृतं पठेन्दरः न च विघ्नं भयं तस्य सर्वसिद्धिवरं प्रभे विद्यार्थी लभते विद्या विद्यार्थी लभते विद्या धनार्थी लभते धनीं पुत्रार्थी लभते पुत्रा मोक्षार्थी लभते गतिं लपेन गणपती स्तोत्रं शर्विल माझे परम प्रभे